मित्रः सहस्रांशुः तपनः सविता रविः हिमांशुः चन्द्रः इन्दुः सुधांशुः निशापतिः मिहिका हिमानी निहारः तुषारः तुहिनं हिमः आकाशः खं गगनं च अम्बरं पुष्करं नभः निशा निशीथिनी रात्रि सर्वरीक्षणदाक्षपा प्रीतिः प्रमदो हर्षः प्रमोद आमोद सम्मदः दैवं दिष्टं भागधेयं भाग्यं नियतिः विधिः बुद्धिः मनीषाधिषणा धीः प्रज्ञासेमुषी मतिः नदी सरित्तरङ्गिणी निम्नगातटनीधुनी आपः पयः सलिलम् उदकं पुष्करं जलम् भूमिः मही धात्री क्षितिः धरित्री वसुमती गृहं गेहं विश्मसद्म उटजं निलयं निकेतनम् अटवी अरण्यं विपिनं गहनं काननं वनं वृक्षः महीरुहः द्रुमः विटपी पादपः तरुः समीरः मारुतः पवनः पवमानः प्रभञ्जनः भाषावाणी गीर्वाणी उक्तिः वचनं वचः शब्दः निनादः रवः नादः स्वनाध्वनिः अन्धकारः अध्वान्तं तमिस्रं तिमिरं तमः सर्पः भुजङ्गः अहिः उरगः विषधरः फणी पीडाबाधा आमनस्यं कष्टं दुःखं व्यथा मार्गः आयनं वर्त्म पन्थानं सरणिः पद्धतिः पत्रं पलाशं छदनं पर्णं छदः दलं पाषाणः प्रस्तरः ग्रावः अश्माशिलादृशत् खगः विहङ्गः विहगः वाजी पक्षी शकुन्तः मनुष्यः मनुजः मर्त्यः पुरुषः मानवः नरः नारी वनिता महिला अङ्गना स्त्री भामिनी वक्त्रं वदनं मुखं तुण्डं लपनम् आननम् कोपः क्रोधः रोषः अमर्षः प्रतिघा क्रुधः इच्छा आकाङ्क्षा स्पृहा वाञ्छा लिप्सा मनोरथः दारुणं भीषणं घोरं भीष्मं भीमं भयङ्करं ताण्डवं नटनं नाट्यं लास्यं नृत्यं नर्तनम् अनुकम्पः घृणा करुणा अनुक्रोशः कृपादया वयस्यः सवयः मित्रं स्निग्धः सखा सुहृत् सुन्दरं मनोहरं चारु शोभनं मञ्जुमञ्जुलं सहिष्णुः सहनः क्षन्ता तितिक्षुः क्षमिता क्षमी प्रभूतं प्रचुरं प्राज्यं भूरि बहुलं बहु कर्कशं कठिनं क्रूरं कठोरं निष्ठुरं दृढं मन्दः तुन्दः परिमृजः अलसः शीतकः अनुष्णः शुनकः भशकः श्वानः कुक्कुरः सारमेयः च द्रव्यं वित्तं विभवं द्रविणम् अर्थं धनं वस्त्रम् आच्छादनं चीरं चेलं वसनम् अंशुकं लोचनं नयनं नेत्रम् ईक्षणं चक्षुः अक्षिणी कर्णः शब्दग्रहौ श्रोत्रं श्रुतिः श्रवणं श्रवः उत्तमाङ्गं शिरः शीर्षं
मूर्धामस्तकं तथा शरीरं कायः देहः गात्रं तनुः विग्रहः आत्मजः तनयः सूनुः अपत्यं सुतः पुत्रः अनलः पावकः अग्निः शिखावान् ज्वलनः वह्निः चित्तं चेतः मनः स्वान्तं हृदयं मानसम् चौरः तस्करः दस्युः स्तेनः मोषकः हारकः शिवं भद्रं कल्याणं क्षेमं कुशलं शुभम्